Hi friends, welcome to Land of Cholas. Maheshwar இரு கொஞ்சம் வெயிட் பண்ணு. पद्मवासीय नमः। अच्युतालदिकादिब्रह्माय निर्महालय महालक्ष्मी समुद्भावान् भावितात्मा महेश्वर्यः महाविमान मध्यस्था महानिद्रा सकोटिकां सर्वाभिधानी सूक्ष्म यविद्या परमार्थ नमः। अनन्तरूपान्तार्थ अधा पुरुषमोहिनी अनेकानेकहस्ता च कालत्रीवर्जिता नमः। ब्रह्मजन्महरपूत गतिर्ब्रह्मशवात्मिकां व्यक्ता ब्राह्मी महारात्रिः प्रकीर्तिता ज्ञानस्वरूप वैराग्य रूपैश्वर्यरूपिणी नमः। धर्मात्मिका ब्रह्ममूर्तिः प्रतिश्रुत प्रमर्थिका अपां योनि स्वयंभूता मानसी तत्त्वसंभव नमः। ईश्वर सत्या प्रोक्ता शङ्करार्थशरीरिणी भवानी चैव रुद्राणि महास्फुलाम्बिका नमः। महेश्वर समुत्पन्ना मुक्तिमुक्तिप्रदायिनी सर्वेश्वरी सर्ववन्द्या नित्यमुक्ता सुमानसा नमः। महेन्द्रोपेन्द्र समिता शाङ्करी सानुवर्तिनी महेन्द्र हितपातिनी नमः। सर्वदेवमया दक्षा समुद्रान्तरवासिनी अकलाङ्कानिराधारं नित्यसिद्धानिरामय नमः। कामधेनुर्बृहद्गर्गा धीमती मौनावासिनासिनी निस्सङ्कल्पनिरान्तका विनयालयप्रदा नमः। ज्वालमाला सहस्राभ्या देवदेवी मनोमया सुरेखा च वसुदेवसंभवा नमः। महेन्द्रभगिनी भक्तिसञ्जारावरा ज्ञानक्रियापराधीता वेदान्तऋषियावती नमः। दक्षिणादाहिकादक्ष सर्वभूतहृदि स्थिता योगमाया विभागज्ञा महामोहागर्यसे नमः। सन्ध्या सर्वसमुद्भूता ब्रह्मवृक्षाश्रयादिभिः बीजान्तसम्भूता महर्षि महावती नमः।